वातापि गणपतिस्तोत्रं ब्रह्मणस्पतिमव्यक्तं ब्रह्मविद्याविशारदं वारणास्यं सुरं वन्दे वातापि गणनायकं पार्वतीस्तन्यपीयूषपिपाशुं मोदकप्रियं वरप्रदायिनं वन्दे वातापि गणनायकं लम्बोदरं गजेशानं भूतिदानपरायणं भूतादिसेवितं वन्दे वातापि गणनायकं वक्रतुण्डं सुरानन्दं निश्चलं निश्चितार्थदं प्रपञ्चभरणं वन्दे वातापि गणनायकं विशालाक्षम्बिदां श्रेष्ठं वेदवाग्मयवर्णितं वीतरागम्बरं वन्दे वातापि गणनायकं सर्वसिद्धान्तसंवेद्यं भक्ता ह्यादनतत्परं योग्ये योगिभिर्विनुतं वन्दे वातापि गणनायकं मोहमोहितमोङ्कार ब्रह्मरूपं सनातनं लोकानं कारणं वन्दे वातापि गणनायकं पीनस्कन्दं प्रसन्नाति मोददं मुदकरायुधं गणनाशनं वन्दे वातापि गणनायकं क्षिप्रसादकं देवं महोत्कटमनामयं मूलाधारस्थितं वन्दे वातापि गणनायकं सिद्धिबुद्धिपतिं शम्भुसूनुं मङ्गलविग्रहं द्रुतपाशाङ्कुशं वन्दे वातापि गणनायकं ऋषिराजस्तुतं शान्तमज्ञानद्वान्ततापनं हेरम्बसुमुखं वन्दे वातापि गणनायकम्